तस्यात्मजास्त्वयुतमीश तस्यात्मजास्त्वयुतम् ईश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. Now again let us repeat. तस्यात्मजास्त्वयुतमीश तस्यात्मजास्त्वयुतम् ईश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. Now let us sing line by line slowly. तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् तस्यात्मजास्त्वयुतम् ईश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. Now again let us sing line by line slowly. तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् तस्यात्मजास्त्वयुतम् ईश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. Now let us sing the full sloka slowly. तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. Now again let us repeat the full sloka. तस्यात्मजास्त्वयुतमीश पुनः सहस्रम् श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स
मुमोच शापम् भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेन. And now let us practice how we should sing in the Parayanams. This version will be little bit faster, okay? तस्यात्मजास्त्वयुतमीश पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासं ऋषये स मुमोच शापं भक्तोत्तमस्तु ऋषिर् अनुग्रहमेव मेने. सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्द. गुरुवायूरप्पा चरणम्.